वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणपुच्छं कपीश्वरं भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षपादकं समुद्रपारकामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठमुक्तवाङ्गियो हितं वच त्वमाशु धैर्यमाश्रयात्रवो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानरा दिनाथ आपशां तथा स रामदूत आश्रय सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरौ निजां सयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरं सुसप्तशास्त्रपारकं विलोक्य रामचन्द्रमा कपीशनाथसेवकं समस्तनीतिमार्गकं प्रशस्य लक्ष्मणं प्रति प्रणम्य बाहुभूषित कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभु प्रचण्डवेगधारिणं नकेन्द्रगर्वहारिणं पणीशमातृगर्वहृद्दशास्य वासनासकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु घातुकं नमामि पुष्पमालिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छकुच्छतुच्छलङ्गदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्वतात्मजेन भास्वतात्वया कृता महा सहायता यथा त्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठ आपधारकां रघुत्तमो विधेहजां निपात्यवालिनं प्रभुस्ततो दशाननं कलम् इमं स्तवं कुजेन्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनग्नि सर्वसम्पदः प्लवङ्गराज सत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्विहः नेत्राङ्गनन्दधरणी वस्त्रेणङ्गवासरे लोकेश्वराख्यपट्टेन हनुमत्ताण्डवं कृतम् इति श्री हनुमत्ताण्डवस्तोत्रं सम्पूर्णम्।